प्रस्तावपद्धतिः। श्रीमान् वेङ्कटनाथार्यः कवितार्किककेसरी वेदान्ताचार्यवर्यो मे सन्निधत्ताम् सदा हृदि। सन्तः श्रीरङ्गपृथ्वीशचरणत्राणशेखराः जयन्ति भुवनत्राणपदपङ्कजरेणवः। सन्तः श्रीरङ्गपृथ्वीशचरणत्राणशेखराः जयन्ति भुवनत्राणपदपङ्कजरेणवः। भरताय परम् नमोऽस्तु तस्मै प्रथमोदाहरणाय भक्तिभाजाम्। यदुपज्ञमशेषतः पृथिव्याम् प्रथितो राघवपादुकाप्रभावः। वर्णस्तोमैर्वकुलसुमनो वासनामुद्वहन्तीम् आम्नायानाम् प्रकृतिमपराम् संहिताम् दृष्टवन्तम्। पादे नित्यप्रणिहितधियम् पादुके रङ्गभर्तुः त्वन्नामानम् मुनिमिह भजे त्वामहम् स्तोतु कामः। दिव्यस्थानात् त्वमिव जगतीम् पादुके गाहमाना पादन्यासम् प्रथममनघा भारती यत्र चक्रे। योगक्षेमम् सकलजगताम् त्वय्यधीनम् स जानन् वाचम् दिव्याम् दिशतु वसुधा श्रोत्रजन्मा मुनिर्मे। नीचेऽपि हन्त तव मूर्धनि निर्विशेषम् तुङ्गेऽपि यन्निविशते निगमोत्तमाङ्गे। प्राचेतस प्रभृतिभिः प्रथमोपगीतम् स्तोष्यामि रङ्गपतिपादुकयोर्युगम् तत्। धत्ते मुकुन्दमणिपादुकयोर्निवेशात् वल्मीकसम्भवगिरा समताम् ममोक्तिः। गङ्गाप्रवाहपतितस्य कियानिव स्यात् रथ्योदकस्य यमुना सलिलाद्विशेषः। विज्ञापयामि किमपि प्रतिपन्नभीतिः प्रागेव रङ्गपतिविभ्रमपादुके त्वाम्। व्यङ्क्तुम् क्षमाः सदसती विगताभ्यसूयाः सन्तः स्पृशन्तु सदयैर्हृदयैः स्तुतिम् ते। अश्रद्दधानमपि नन्वधुना स्वकीये स्तोत्रे नियोजयसि माम् मणिपादुके त्वम्। देवः प्रमाणमिह रङ्गपतिस्तथा त्वे तस्यैव देवि पदपङ्कजयोर्यथा त्वम्। यदाधारम् विश्वम् गतिरपि च यस्तस्य परमा तमप्येकाधत्से दिशसि च गतिम् तस्य रुचिरा। कथम् सा कंसारेर्द्रुहिणहर दुर्बोधमहिमा कवीनाम् क्षुद्राणाम् त्वमसि मणिपादुस्तुतिपदम्। श्रुतप्रज्ञासम्पन्महितमहिमानः कति कति स्तुवन्ति त्वाम् सन्तः श्रुतिकुहरकण्डूहरगिरः। अहम् त्वल्पस्तत्त्वत् यदिह बहुजल्पामि तदपि त्वदायत्तम् रङ्गक्षितिरमणपादावनिविदुः। यदेशस्तौमि त्वाम् त्रियुगचरणत्रायिनि ततः महिम्नः काहानिस्तव मम तु सम्पन्निरवधिः। शुनालीढाकामम् भवतु सुरसिन्धुर्भगवती तदेषा किम् भूता स तु सपदि सन्तापरहितः। मितप्रेक्षालाभक्षणपरिणमत्पञ्चशपदा मदुक्तिस्त्वय्येषा महितकविसम्रम्भविषये। न कस्येयम् हास्या हरिचरणधात्रिक्षितितले मुहुर्वात्याधूते मुखपवनविस्फूर्जितमिव। निःसन्देहनिजापकर्षविषयोत्कर्षोऽपि हर्षोदय प्रत्यूढक्रमभक्तिवैभवभवद्वय्यात्यवाचालितः। रङ्गाधीशपदत्रवर्णनकृतारम्भैर्निगुम्भैर्गिराम् नर्मास्वादिषु वेङ्कटेश्वरकविर्नासीरमासीदति। रङ्गक्ष्मापतिरत्नपादु भवतीम् तुष्टूषतो मे जवात् जृम्भन्ताम् भवदीय सिञ्जितसुधा सन्दोहसन्देहदाः। श्लाघाघूर्णितचन्द्रशेखरजटाजङ्घालगङ्गापयः
त्रासादेश विशृङ्खल प्रसरणोत्सिक्ता स्वयं सूक्तयः हिमवन्नलसेतु मध्यभाजाम् भरताभ्यर्चितपादुकावतंसः अतपोधनधर्मतः कवीनाम् अखिलेष्वस्मि मनोरथेष्वबाह्यः अनिदम् प्रथमस्य शब्दराशेः अपदम् रङ्गधुरीन पादुके त्वाम् गतभीतिरभिष्टुवन् विमोहात् परिहासेन विनोदयामि नाथम् वृत्तिभिर्बहुविधाभिराश्रिता वेङ्कटेश्वर कवेः सरस्वती अद्य रङ्गपतिरत्नपादुके नर्तकीव भवतीम् निषेवताम् अपारकरुणाम्बुधेस्तव खलु प्रसादादहम् विधातुमपि शक्नुयाम् शतसहस्रिकाम् संहिताम् तथापि हरिपादुके तव गुणौघलेशस्थितेः उदाहृतिरियम् भवेदिति मितापि युक्ता स्तुतिः अनुकृतनिजनादाम् सूक्तिमापादयन्ती मनसि वचसि च त्वम् सावधाना मम स्याः निशमयति यथासौ निद्रया दूरमुक्तः परिषदि सह लक्ष्म्या पादुके रङ्गनाथः त्वयि विहिता स्तुतिरेषा पदरक्षिणि भवति रङ्गनाथपदे तदुपरि कृता सपर्या नमतामिव नाकिनाम् शिरसि त्वयि विहिता स्तुतिरेषा पदरक्षिणि भवति रङ्गनाथपदे तदुपरि कृता सपर्या नमतामिव नाकिनाम् शिरसि इति श्रीपादुकासहस्रे प्रस्तावपद्धतिः प्रथमा कवितार्किकसिंहाय कल्याणगुणशालिने श्रीमते वेङ्कटेशाय वेदान्तगुरवे नमः।